दशमस्कन्धः अथ पञ्चचत्वारिंशोऽध्यायः 45th chapter from sloka 31. गुरुकुले वासं इच्छन्तौ उपजग्मतुः यास्यं सान्दीपनिं नाम ह्यवन्ति पुरवासिनम् प्रसाद्य तौ दान्तौ गुरौ वृत्तिमनिन्दिता यन्तौ उपेतौ स्म भक्त्या देवमिवादुतौ द्विजवरस्तुष्टः शुद्धभावानुवृत्तिभिः च वेदानखिलान् साङ्गोपनिषदो गुरुः रहस्यं धनुर्वेदं न्यापतथान् तथा तथा च अन्वीक्षिकीं विद्यां राजनीतिं च षड्विधा सरहस्यं धनुर्वेदं धर्मान्यायपथांस्तथा तथा च अन्वीक्षिकीं विद्यां राजनीतिं च षड्विधाम् सर्वं नरवरश्रेष्ठौ सर्वविद्या प्रवर्तकौ निगदमात्रेण तौ सञ्जगृततुर्नृप अहोरात्रेः चतुष्षष्ट्या संयत्तौ तावती कलाः गुरुदक्षिणया आचार्यं छन्दयामास तुर्नृप चतुष्षष्ट्या संयत्तौ तावती कलाः गुरुदक्षिणया आचार्यं छन्दयामास तुर्नृपः तयोस्तं महिमानमद्भुतम्
विजस्तयोस्तं महिमानमद्भुतम् विजस्तयोस्तं महिमानमद्भुतम् राजन्नति मानुषीं मतिम् संरक्ष राजन्नतिमानुषीं मतिम् संरक्ष राजन्नतिमानुषीं मतिम् सम्मन्त्य पत्न्या समहार्णवे मृतम् सम्मन्त्य पत्न्या समहार्णवे मृतम् सम्मन्त्य पत्न्या समहार्णवे मृतम् कालं प्रभासे वरयां बभूवः कालं प्रभासे वरयां बभूवः कालं प्रभासे वरयां बभूवः योस्तयोस्तं महिमानमद्भुतम् संरक्ष राजन्नतिमानुषीं मतिम् सम्मन्त्य पत्न्या समहार्णवे मृतम् कालं प्रभासे वरयां बभूवः यथारुह्य महारथौ रथम् यथारुह्य महारथो रथम् यथारुह्य महारथो रथम् प्रभासमासाद्य दुरन्त विक्रमौ प्रभासमासाद्य दुरन्त विक्रमो प्रभासमासाद्य दुरन्त विक्रमो उपव्रज्य निषीदतु क्षणम् वेलामुपव्रज्य निषीदतु क्षणम् वेलामुपव्रज्य निषीदतु क्षणम् विदित्वार्हणमाहरत्तयोः सिन्धुर्विदित्वार्हणमाहरत्तयोः तथेत्यथारस्य महारथो रथम् प्रभासमासाद्य दुरन्त विक्रमो वेलामुपव्रज्य निषीदतु क्षणम् सिन्धुर्विदित्वार्हणमाहरत्तयोः समाह भगवानाशु गुरुपुत्रः प्रदीयताम् भगवानाशु गुरुपुत्रः प्रदीयताम् भगवानाशु गुरुपुत्रः प्रदीयताम् लोको इह त्वया ग्रस्तो बालको महतोर्विना योऽसोऽभिनक्तया ग्रस्तो बालको महतोर्विना योऽसोऽभिनक्तया ग्रस्तो बालको महतोर्विना तमाह भगवानाशु गुरुपुत्रः प्रदीयताम् योऽसोऽभिनक्तया ग्रस्तो बालको महतोर्विना समुद्र उवाच समुद्र उवाच समुद्र उवाच देवाहर्षमहं देवदैत्यः पञ्चजनो महान् नैवाश्रमहं देवदैत्यः पञ्चजनो महान् नैवाश्रमहं देवदैत्यः पञ्चजनो महान् जल जल कृष्ण शङ्करूपधरोऽसुरः अन्तर्जलधरः कृष्णशङ्करोपधरोऽसुरः अन्तर्जलधरः कृष्णशङ्करोपधरोऽसुरः समुद्र उवाच नैवाश्रमहं देवदैत्यः पञ्चजनो महान् अन्तर्जलधरः कृष्णशङ्करोपधरोऽसुरः तेनाहृतो नूनं तच्छुत्वा सत्वरं प्रभुः आस्ते तेनाहृतो नूनं तच्छुत्वा सत्वरं प्रभुः आस्ते तेनाहृतो नूनं तच्छुत्वा सत्वरं प्रभुः विश्यतं हत्वा नापश्यत् उदरे अर्भकम् जलमाविश्यतं हत्वा नापश्यत् उदरे अर्भकम् जलमाविश्यतं हत्वा नापश्यत् उदरे अर्भकम् आस्ते तेनाहृतो नूनं तच्छुत्वा सत्वरं प्रभुः जलमाविश्यतं हत्वा नापश्यत् उदरे अर्भकम् प्रभवं शङ्खम् आदाय रथमागमत् रङ्गप्रभवं शङ्खमादाय रथमागमत् रङ्गप्रभवं शङ्खमादाय रथमागमत् संयमनी नाम यमस्य दयितां पुरी संयमनी नाम यमस्य दयितां पुरीं ततः संयमनी नाम यमस्य दयितां
जनार्दन शङ्खं प्रदद्मो सहलायुधः जनार्दनशङ्खं प्रदद्मो सहलायुधः जनार्दनशङ्खं प्रदद्मो सहलायुधः शङ्खनिर्नादमाकर्ण्य प्रजा संयमनो यमः शङ्खनिर्नादमाकर्ण्य प्रजा संयमनो यमः शङ्खनिर्नादमाकर्ण्य प्रजा संयमनो यमः जनार्दनशङ्खं प्रदद्मो सहलायुधः शङ्खनिर्नादमाकर्ण्य प्रजा संयमनो यमः पर्यामहतीं चक्रे भक्त्युपबृंहिताम् महतीं चक्रे भक्त्युपबृंहिताम् महतीं चक्रे भक्त्युपबृंहिताम् वनत कृष्णन् सर्वभूताशयालयम् कृष्णं सर्वभूताशयालयम् कृष्णं सर्वभूताशयालयम् मनुष्य हे विष्णो युवयो करवाम किम् लीला मनुष्य हे विष्णो युवयो करवाम किम् लीला मनुष्य हे विष्णो युवयो करवाम किम् तयोः महतीं चक्रे भक्त्युपबृंहिताम् उवाच मातः कृष्णं सर्वभूताशयालयम् लीला मनुष्य हे विष्णो युवयो करवाम किम् भगवानुवाच श्रीभगवानुवाच गुरुपुत्रमिहानीतं निज कर्म निबन्धनम् गुरुपुत्रमिहानीतं निजकर्म निबन्धनम् गुरुपुत्रमिहानीतं निजकर्म निबन्धनम् मानयस्व महाराज मच्छासन पुरस्कृतः आनयस्व महाराज मच्छासन पुरस्कृतः आनयस्व महाराज मच्छासन पुरस्कृतः श्रीभगवानुवाच गुरुपुत्रमिहानीतं निजकर्म निबन्धनम् आनयस्व महाराज मच्छासन पुरस्कृतः तेन उपानीतं गुरुपुत्रं यदुत्तमो तेनोपानीतं गुरुपुत्रं यदुत्तमो तथेति तेनोपानीतं गुरुपुत्रं यदुत्तमो स्वगुरवे भूयः वृणीष्वेति तमूचतुः दत्तासगुरवे भूयः वृणीष्वेति तमूचतुः दत्तासगुरवे भूयः वृणीष्वेति तमूचतुः तथेति तेन उपानीतं गुरुपुत्रं यदुत्तमो दत्तासगुरवे भूयः वृणीष्वेति तमूचतुः गुरुवाच गुरुरुवाच सम्यक् सम्पादितो वत्स भवद्भ्यां गुरुनिष्कयः सम्यक् सम्पादितो वत्स भवद्भ्यां गुरुनिष्कयः सम्यक् सम्पादितो वत्स भवद्भ्यां गुरुनिष्कयः मद्विद गुरो कामानामवशिष्यते गुरो कामानामवशिष्यते को न युष्मद्विध गुरो कामानामवशिष्यते गुरुरुवाच सम्यक् सम्पादितो वत्स भवद्भ्यां गुरुनिष्कयः को न युष्मद्विध गुरो कामानामवशिष्यते स्वगृहं वीरो कीर्तिर्वामस्तु पावनी गच्छतं स्वगृहं वीरो कीर्तिर्वामस्तु पावनी गच्छतं स्वगृहं वीरो कीर्तिर्वामस्तु पावनी छन्दांसि यातयामानि भवन्तिह परत्र च छन्दांसि यातयामानि भवन्तिह परत्र च छन्दांसि यातयामानि भवन्तिह परत्र च गच्छतं स्वगृहं वीरो कीर्तिर्वामस्तु पावनी छन्दांसि यातयामानि भवन्तिह परत्र च एवं मनुज्ञातो रथेन अनिलरंहसा रथेन अनिलरंहसा
आयातो स्वपुरं तात पर्जन्यैनदेन वै आयातो स्वपुरं तात पर्जन्यैनदेन वै आयातो स्वपुरं तात पर्जन्यैनदेन वै पुरुषैकमनुज्ञातो रथेन हरिरंहसा आयातो स्वपुरं तात पर्जन्यैनदेन वै नंदन प्रजा सर्वा दृष्ट्वा राम जनार्दनो उपत्यन्त्यो बह्वहानि नष्टलब्धधनायिग अपश्यन्तो बह्वहानि नष्टलब्धधनायिग अपश्यन्तो बह्वहानि नष्टलब्धधनायिग समनन्दं प्रजाः सर्वा दृष्ट्वा रामजनार्दनो अपश्यन्तो बह्वहानि नष्टलब्धधनायिग श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गुरुपुत्रानयनं नाम पूर्वार्धे गुरुपुत्रानयनं